लक्ष्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वजिसाक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अखण्डानन्दबोधाय शिष्यसन्तापहारिणे सच्चिदानन्दरूपाय तस्मै श्री गुरुवे नमः। सरस्वती वंदना। मां सरस्वती એ વાણીની દેવી છે અને આપણે કર્મકાંડમાં વાણીનો ઉપયોગ કરવો પડે અને જો વાણી આપણી સુસંસ્કારી ન હોય તો એનો પ્રભાવ પેદા થતો નથી। આપણે ભાવના કરીએ કે માં સરસ્વતીની ભાવભરી વંદના કરી આપણામાં પણ યોગ્ય ભાવ પેદા થાય। लक्ष्मीर्मेधाधरा पुष्टि गौरी तुष्टि प्रभाद्रुति एताभिमाहि तनुवे अष्टाभिर्मा सरस्वती। सरस्वत्यै नमो नित्यं भद्रकाले नमो नमः। वेद वेदान्त वेदांग विद्यास्थानेभ्य एव च। माता स्तवतीय पद पंकज भक्ति युक्ता एतां भजन्ते निखिलान् परान् विहाय। ते निर्लिप्तमिह यान्ति कलेवरेण गौरीन वायु गगनाम्बुविनिर्मितेन। व्यासवन्दना। व्यासाय विष्णुरूपाय व्यासरूपाय वैष्णवे नमो वे ब्रह्मनिधये वासिष्ठाय नमो नमः। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दाय यतपात्रनेत्र। येन त्वया भारतशैल्यपूर्ण प्रज्वालितो ज्ञानमया प्रदीप। प्रज्वालितो ज्ञानमया प्रदीप। साधनादि पवित्रीकरणम् परम सुखदं केवलं ज्ञानमूर्तिं गन्धातीतं गगनसदृशम्।